उग्रकाली का यह प्रचंड तांत्रिक शत्रु नाशक मंत्र बजाकर यदि आपने एक बार भी सुन लिया तो आज से आपका दुश्मन अपने ही बुरे कर्मों से खुद खत्म होने लगेगा, क्योंकि यह मां काली की उस उग्र शक्ति का जागरण है जो दुष्टों को संहार करने के लिए ही प्रकट होती है। आप में से कई लोग ऐसे भी होंगे जिनके जीवन में बिना कारण बाधाएं आने लगती है, अचानक परेशानियां बढ़ जाती हैं या कोई अदृश्य शक्ति आपको रोकने की कोशिश करती है, तो समझ लीजिए कि आपके पीछे कहीं न कहीं शत्रु की नकारात्मक ऊर्जा, जादू टोना या किसी की कुदृष्टि सक्रिय है। भक्तों, इस मंत्र के प्रभाव से जैसे ही यह दिव्य शक्ति जागृत होती है वैसे ही दुष्ट शत्रु की सोच उलझने लगती है, उसका ईर्ष्यालु मन अशांत हो जाता है और वह स्वयं अपने गलत निर्णय को सुधारने की कोशिश करने लगता है। जो शत्रु आपको नुकसान पहुंचाने की योजना बनाता है वह अपनी ही चालों में फंसकर कमजोर पड़ने लगता है। भक्तों, यदि किसी ने आपके ऊपर जादू टोना, तंत्र मंत्र या भूत प्रेत जैसी नकारात्मक शक्तियों का प्रयोग किया है तो यह ऊर्जा उन सभी प्रभावों को उसी क्षण निष्प्रभावी कर देगी और उन्हें लौटाकर उसी दिशा में भेज देगी जहां से वे आएंगे। मां काली की यह उग्र ऊर्जा शत्रु के साहस, उसके घमंड और उसकी दुष्ट प्रवृत्ति को धीरे धीरे समाप्त कर देती है। यदि आपके जीवन में भी कोई ऐसा दुष्ट शत्रु है जो बार बार आपको परेशान कर रहा है या आपकी राह में रुकावट बन रहा है, तो इस शक्ति को श्रद्धा के साथ अपने जीवन में स्थान दें। धीरे धीरे आप स्वयं अनुभव करेंगे कि वह शत्रु अपनी ही गलतियों से गिर रहा है, उसकी शक्ति कम होती जा रही है और उसका प्रभाव आपके जीवन से खत्म होता जा रहा है। यही इस दिव्य ऊर्जा का वास्तविक प्रभाव है जो बिना सीधे संघर्ष के भी आपको सुरक्षित और विजयी बना सकता है। भक्तों, बस आप इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार श्रवण करें। ओम क्रीम क्लीम कुरुम भ्रम कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसंधिं च क्षणेन खंडय खंडय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीड़ां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारम च समूलम नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारम च प्रसरय प्रसरय मम समस्त विघ्न आवरणम भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ओम क्रीम क्लीम कुरुम भ्रम कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसंधिं च क्षणेन खंडय खंडय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीड़ां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारम च समूलम नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारम च प्रसरय प्रसरय मम समस्त विघ्न आवरणम भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ओम क्रीम क्लीम कुरुम भ्रम कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसंधिं च क्षणेन खंडय खंडय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीड़ां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारम च समूलम नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारम च प्रसरय प्रसरय मम समस्त विघ्न आवरणम भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्र चंड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय। महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय। सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय। मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु। दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय। वैरी समूहं विद्रावय विद्रावय। अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी शाकिनी पीडां च शीघ्रं हर हर। शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय। महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय। सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय। मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु। दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय। वैरी समूहं विद्रावय विद्रावय। अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी शाकिनी पीडां च शीघ्रं हर हर। शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय। महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय। सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय। मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु। दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय। वैरी समूहं विद्रावय विद्रावय। अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी शाकिनी पीडां च शीघ्रं हर हर। शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय। महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय। सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय। मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु। दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय। वैरी समूहं विद्रावय विद्रावय। अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी शाकिनी पीडां च शीघ्रं हर हर। शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय। महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय। सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय। मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु। दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय। वैरी समूहं विद्रावय विद्रावय। अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी शाकिनी पीडां च शीघ्रं हर हर। शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय। महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय। सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय। मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु। दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्वकुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्ववैरिणः दह दह भीषणनादेन कम्पय कम्पय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्यकाली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। ॐ क्रीं क्लीं कुरुं भ्रौं कालिकायै उग्रचण्ड विकराल रूपिण्यै महाभीषण कराल वदनायै दुष्ट दलन शक्त्यै मम अरिजनानां कुप्रवृत्तिं दुर्भिसन्धिं च क्षणेन खण्डय खण्डय वैरी समूहं विद्रावय विद्रावय अदृश्य अभिचार जालं ग्रह बाधा पिशाच दोषं डाकिनी साकिनी पीडां च शीघ्रं हर हर शत्रु चेतनां शत्रु बलं तस्य सर्व कुत्सित विचारं च समूलं नाशय नाशय महाकाली क्रोधाग्निना सर्व वैरिणः दह दह भीषणनादेन कंपय कंपय अधो नय नय सर्वतः मम जय प्रभाम तेजो विस्तारं च प्रसरय प्रसरय मम समस्त विघ्न आवरणं भस्मी करोतु दिव्य काली कवचेन रक्ष रक्ष स्वाहा। यदि आप चाहते हैं कि आपका सभी शत्रु अपने आप समाप्त हो जाए और आपके जीवन में हमेशा शांति बनी रहे, तो आप सही कर्म करते रहें और इस मंत्र पाठ को 51 या 108 दिनों तक नित्य एक बार पूरा सुनें। वीडियो को लाइक शेयर करें और इस दिव्य शक्ति को अधिक से अधिक लोगों तक पहुंचाएं। धैर्य रखें, मां काली की यह कृपा आपके हर दुष्ट शक्ति को समाप्त करने की सामर्थ्य रखती है। भक्तों।